श्री आञ्जनेय द्वादशनाम स्तोत्रम् हनुमानं जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसखः पिङ्गाक्षो मितविक्रमः उदती कर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं सर्वत्र विजयी भवेत्। श्री आञ्जनेय द्वादशनाम स्तोत्रम् हनुमानं जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसखः पिङ्गाक्षो मितविक्रमः उदती कर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं सर्वत्र विजयी भवेत्। श्री आञ्जनेय द्वादशनाम स्तोत्रम् हनुमानं जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसखः पिङ्गाक्षो मितविक्रमः उदती कर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं सर्वत्र विजयी भवेत्। श्री आञ्जनेय द्वादशनाम स्तोत्रम् हनुमानं जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसखः पिङ्गाक्षो मितविक्रमः उदती कर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं सर्वत्र विजयी भवेत्। श्री आञ्जनेय द्वादशनाम स्तोत्रम् हनुमानं जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसखः पिङ्गाक्षो मितविक्रमः उदती कर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं सर्वत्र विजयी भवेत्। श्री आञ्जनेय द्वादशनाम स्तोत्रम् हनुमानं जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसखः पिङ्गाक्षो मितविक्रमः उदती कर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं सर्वत्र विजयी भवेत्। श्री आञ्जनेय द्वादशनाम स्तोत्रम् हनुमानं जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसखः पिङ्गाक्षो मितविक्रमः उदती कर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं सर्वत्र विजयी भवेत्।
श्री आञ्जनेय द्वादशनामि स्तोत्रम् हनुमानं जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसखः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं सर्वत्र विजयी भवेत्। श्री आञ्जनेय द्वादशनामि स्तोत्रम् हनुमानं जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसखः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं सर्वत्र विजयी भवेत्। श्री आञ्जनेय द्वादशनामि स्तोत्रम् हनुमानं जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसखः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं सर्वत्र विजयी भवेत्। श्री आञ्जनेय द्वादशनामि स्तोत्रम् हनुमानं जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसखः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं सर्वत्र विजयी भवेत्। श्री आञ्जनेय द्वादशनामि स्तोत्रम् हनुमानं जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसखः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं सर्वत्र विजयी भवेत्। श्री आञ्जनेय द्वादशनामि स्तोत्रम् हनुमानं जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसखः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं सर्वत्र विजयी भवेत्। श्री आञ्जनेय द्वादशनामि स्तोत्रम् हनुमानं जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसखः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं सर्वत्र विजयी भवेत्।
श्री आञ्जनेय द्वादशनाम स्तोत्रम् हनुमानं जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसखः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं सर्वत्र विजयी भवेत्। श्री आञ्जनेय द्वादशनाम स्तोत्रम् हनुमानं जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसखः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं सर्वत्र विजयी भवेत्। श्री आञ्जनेय द्वादशनाम स्तोत्रम् हनुमानं जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसखः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं सर्वत्र विजयी भवेत्। श्री आञ्जनेय द्वादशनाम स्तोत्रम् हनुमानं जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसखः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं सर्वत्र विजयी भवेत्। श्री आञ्जनेय द्वादशनाम स्तोत्रम् हनुमानं जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसखः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं सर्वत्र विजयी भवेत्। श्री आञ्जनेय द्वादशनाम स्तोत्रम् हनुमानं जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसखः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं सर्वत्र विजयी भवेत्। श्री आञ्जनेय द्वादशनाम स्तोत्रम् हनुमानं जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसखः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं सर्वत्र विजयी भवेत्।
श्री आञ्जनेय द्वादशनामि स्तोत्रम् हनुमानं जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसखः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्यो भयन्नास्ति सर्वत्र विजयी भवे। श्री आञ्जनेय द्वादशनामि स्तोत्रम् हनुमानं जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसखः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्यो भयन्नास्ति सर्वत्र विजयी भवे। श्री आञ्जनेय द्वादशनामि स्तोत्रम् हनुमानं जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसखः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्यो भयन्नास्ति सर्वत्र विजयी भवे। श्री आञ्जनेय द्वादशनामि स्तोत्रम् हनुमानं जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसखः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्यो भयन्नास्ति सर्वत्र विजयी भवे। श्री आञ्जनेय द्वादशनामि स्तोत्रम् हनुमानं जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसखः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्यो भयन्नास्ति सर्वत्र विजयी भवे। श्री आञ्जनेय द्वादशनामि स्तोत्रम् हनुमानं जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसखः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्यो भयन्नास्ति सर्वत्र विजयी भवे। श्री आञ्जनेय द्वादशनामि स्तोत्रम् हनुमानं जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसखः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्यो भयन्नास्ति सर्वत्र विजयी भवे।
श्री आञ्जनेय द्वादशनामि स्तोत्रम् हनुमानं जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसखः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं सर्वत्र विजयी भवे। श्री आञ्जनेय द्वादशनामि स्तोत्रम् हनुमानं जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसखः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं सर्वत्र विजयी भवे। श्री आञ्जनेय द्वादशनामि स्तोत्रम् हनुमानं जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसखः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं सर्वत्र विजयी भवे। श्री आञ्जनेय द्वादशनामि स्तोत्रम् हनुमानं जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसखः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं सर्वत्र विजयी भवे। श्री आञ्जनेय द्वादशनामि स्तोत्रम् हनुमानं जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसखः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं सर्वत्र विजयी भवे। श्री आञ्जनेय द्वादशनामि स्तोत्रम् हनुमानं जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसखः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं सर्वत्र विजयी भवे। श्री आञ्जनेय द्वादशनामि स्तोत्रम् हनुमानं जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसखः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं सर्वत्र विजयी भवे।
श्री आञ्जनेय द्वादशनामि स्तोत्रम् हनुमानं जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसखः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्यो भयन्नास्ति सर्वत्र विजयी भवे। श्री आञ्जनेय द्वादशनामि स्तोत्रम् हनुमानं जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसखः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्यो भयन्नास्ति सर्वत्र विजयी भवे। श्री आञ्जनेय द्वादशनामि स्तोत्रम् हनुमानं जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसखः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्यो भयन्नास्ति सर्वत्र विजयी भवे। श्री आञ्जनेय द्वादशनामि स्तोत्रम् हनुमानं जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसखः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्यो भयन्नास्ति सर्वत्र विजयी भवे। श्री आञ्जनेय द्वादशनामि स्तोत्रम् हनुमानं जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसखः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्यो भयन्नास्ति सर्वत्र विजयी भवे। श्री आञ्जनेय द्वादशनामि स्तोत्रम् हनुमानं जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसखः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्यो भयन्नास्ति सर्वत्र विजयी भवे। श्री आञ्जनेय द्वादशनामि स्तोत्रम् हनुमानं जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसखः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्यो भयन्नास्ति सर्वत्र विजयी भवे।
श्री आञ्जनेय द्वादशनामि स्तोत्रम् हनुमानं जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसखः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाताश्च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्।